శ్రీ దక్షిణామూర్తి వర్ణమాలా స్తోత్రం. ఓమిత్యేతదస్య బుధైర్నామ గృహీతం యద్భాసేదం భాతి సమస్తం వియదాది యస్యాజ్ఞాతః स्वस्वपदस्था विधिमुख्याः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नम्राङ्गानां भक्तिमतां यः पुरुषार्थान् दत्त्वा क्षिप्रं हन्ति च तत्सर्वविपत्तिः। पादाम्भोजध्वस्तनिजापत्स्मृतिमीशं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मोहध्वस्यै वैणिकवैयासिकमुख्याः संविन्मुद्रा पुस्तकवीणाक्षगुणाढ्यं हस्ताम्भोजैर्बिभ्रतमाराधितवन्तः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। भद्रारूढं भद्रदमाराधयितॄणां भक्तिश्रद्धापूर्वकमीशं प्रणमन्ति। आदित्यायं वाञ्छितसिद्ध्यै करुणाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। गर्भान्तस्थः प्राणिनयेते भवपाशः छेदे दक्षं निश्चितवन्तः शरणं यम्। आराध्याङ्घ्रि प्रस्फुरदम्भोरुहयुग्मं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। वक्त्रं धन्याः संसृतिवार्धेरतिमात्रात् भीताः सन्तः पूर्ण शशाङ्कद्युतियस्य सेवन्ते ध्यासीनमनन्तं वटमूलं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तेजस्तोमैरङ्गदसङ्घट्टितभास्वन् माणिक्योद्धैर्भासितविश्वो रुचिरैर्यः तेजोमूर्तिं खानिलतेजः प्रमुखाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। दध्याद्यादिद्रव्यककर्माण्यखिलानि त्यक्त्वा काङ्क्षां कर्मफलेष्वत्र करोति। यज्ञिज्ञासारूपफलाद्धीक्षितिदेवः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। क्षिप्रं लोकेयं भजमानः पृथुपुण्यः प्रध्वस्ताधिः प्रोज्झित संसृत्यखिलार्तिः प्रत्यग्भूतं ब्रह्म परं संरमते यः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नानेत्येवं यन्मनुमध्यस्थितवर्णान् भक्ताः काले वर्णगृहीतेः प्रजपन्तः मोदन्ते सम्प्राप्त समस्तश्रुतितन्त्राः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मूर्तिच्छाया निर्जितमन्दाकिनिकुन्द प्रालेयाम्भोरासिसुधाभूतिसुरेभः यस्याभ्राभाहासविधौ दक्षशिरोधिः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्वीचीवल्लिविराजत्सुरसिन्धुं नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। येन ज्ञातेनैव समस्तं विदितं स्यात् अस्मादन्यद्वस्तु जगत्यां शशशृङ्गं यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मत्तो मारो यस्य ललाटाक्षि भवाग्नि स्फूर्जत्कीलप्रोषित भस्मीकृतदेहः तद्भस्मासीद्यस्य सुवासः पटवासः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। अम्भोराशौ संसृतिरूपे लुठतां तत् पारं गन्तुं यत्पदभक्तिर्दृढनौका। सर्वाराध्यं सर्वगमानन्दपयोधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मेधावी स्यादिन्दुवतं संधृतवीणं कर्पूराभं पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन् यस्य वपुर्द्राङ्निमिषार्थं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। धाम्नां धाम प्रौढरुचीनां परमं यत्सूर्यादीनां यस्य सहेतुर्जगदादेः एतावान्यो यस्य न सर्वेश्वरमीड्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। प्रत्याहारप्राणनिरोधादिप्रयत्नैः भक्तैर्दान्तैः संयतचित्तैर्यतमानैः स्वात्मन्येन ज्ञायत एव त्वरया यः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। ज्ञांसीभूतान् प्राणिन एतान् फलदाता चित्तान्तस्थः प्रेरयति स्वे सकलेऽपि कृत्ये देवः प्राक्तनकर्मानुसरः सन् तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। प्रज्ञामात्र प्रापितसंविन्निजभक्तं प्राणाक्षादेः प्रेरयितारं प्रणवार्थं प्राहुः प्राज्ञायं विदितानुश्रवतत्त्वाः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यस्य ज्ञानादेव नृणां संसृतिबोधो यस्य ज्ञानादेव विमोक्षो भवतीति स्पष्टं ब्रूते वेदशिरो देशिकमाद्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। छन्ने विद्यारूपवटे नैव च विश्वं यत्राध्यस्तं जीवपरे सत्त्वमपीदं भानुर्भानुष्वम्बुवदस्ताखिलदोषं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। स्वापस्वप्नौ जाग्रदवस्थापि न तत्र प्राणश्चेतः सर्वगतो यः सकलात्मा कूटस्थो यः केवलसच्चित्सुखरूपः तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। हाहेत्येवं विस्मयमीयुर्मुनिमुख्याः ज्ञाते यस्मिन् स्वात्मतया नात्मविमोहः प्रत्यग्भूते ब्रह्मणि यातः कथमित्थं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यैषा रम्यैर्मत्तमयूराभिधवृत्तैः आदौ क्लप्ता यन्मनुवर्णैर्नुतिभङ्गी तामेवैतां दक्षिणवक्त्रः कृपया सा पूरीकुर्याद्देशिकसम्राट् परमात्मा। इति श्रीमदादिशङ्कराचार्य विरचित श्री दक्षिणामूर्ति वर्णमाला स्तोत्रम्।